अथ श्री दुर्गा स्तोत्रम् नमस्ते शरण्ये शिवे सानुकम्पे नमस्ते जगद्व्यापिके विश्वरूपे नमस्ते जगद्वन्द्यपादारविन्दे नमस्ते त्राहि दुर्गे नमस्ते जगच्चिन्त्यमानस्वरूपे नमस्ते महायोगिनी ज्ञानरूपे नमस्ते नमस्ते सदानन्दरूपे नमस्ते जगत्तारिणि दुर्गे अनाथस्य दीनस्य तृष्णातुरस्य भयार्तस्य भीतस्य बद्धस्य जन्तोः त्वमेका गतिर्देवी निस्तारकर्त्री नमस्ते जगत्तारिणी त्राहि दुर्गे अरण्ये रणे तारुणे शत्रुमध्ये नले सागरे प्रान्तरे राजगेहे त्वमेका गतिर्देवि निस्तारनौका नमस्ते जगत्तारिणी त्राहि दुर्गे अपारे महादुस्तरेऽन्त्यन्तघोरे मत्सागरे मञ्जता रेह भाजां त्वमेका गतिर्देवि निस्तारहेतुः नमस्ते जगद्तारिणी त्राहि दुर्गे नमश्चण्डिके चण्डदुर्दण्डलीला नमुत्खण्डिता खण्डिता शेषशत्रो त्वमेका गतिर्देवि निस्तारबीजं नमस्ते जगत्तारिणी त्राहि दुर्गे त्वमेवाघभावाधृता सत्यवादी न्यजाता जिता क्रोधनात् क्रोधनिष्ठा इडा पिङ्गला त्वं सुषुम्ना च नाडी नमस्ते जगत्तारिणी त्राहि दुर्गे नमो देवि दुर्गे शिवेम्बीमनादे सरस्वत्यरुन्धस्य मोघस्वरूपे विभूति सति त्वं नमस्ते जगत्तारिणी त्राहि दुर्गे शरणमसि सुराणां सिद्धविद्याधराणां मुनिमनुजपशूनां दस्युभिस्त्रीसितानां नृपतिग्रहणगतानां व्याधिभिः पीडितानां त्वमसि शरणमेका देवी दुर्गे प्रसीद इदम स्त्रोत्र तो मैं प्रोक्तमापदुद्धार हेतुक ध्यमेकसध्यम वा पठना घोरसकटा मुच्यते नात्र सन्देहो भुवि स्वर्गर सातले सर्वं वा श्लोकमेकं वा यह पठेत् भक्तिमान् सदा स सर्वं दुष्कृतं त्यक्ता प्राप्नोति परं पदं पटनादस्य देवेशि किं न सिध्यति भूतले स्तवराजमिदं देवी संक्षेपात्यथितं मया इति सिद्धेश्वरीतन्त्रे हरगौरीसंवादे श्रीदुर्गा आपदुद्धारकस्तोत्रं समाप्तम्